परिधयः त्रिसप्तसविधः कृताः देवायत्यज्ञं तन्वानाः अबद्धं पुरुषं वसुं तं यज्ञं बर्हिः प्रोक्षन् पुरुषं जातवग्रदः तेन देवा अयजन्त साभ्या ऋषयस्य ये तस्माद्यज्ञात् सर्वभूतः संवृतं पुरुषराज्यं वसोगस्तागश्चक्रे वायव्यान् अरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वभूतः रजः सामान्ययज्ञरे छन्दागं च यज्ञरे तस्माद् यजस्तस्मादजायत तस्मादस्व अजायन्त एके च भयारतः गावो हयज्ञरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं यदतुः अतिधाव्यकल्पयन् मुखङ्किवस्य गोर्बाहो गावो रूपादाविश्चयते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः पूरोदस्य यद्वैश्यः मध्यागं श्रोत्र अजायत चन्द्रमा मनसो जातः चक्षुः सूर्य अजायत मुखादिन्द्रस्याग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं श्रीविष्णोऽद्यौ समवर्तत अभ्यां गोमेद्रिश्रोत्रात् तथा लोकागमकल्पयन् वेदा